नमः वार्तावली दर्शकेभ्यः। त्रिज्या प्रभागान्तर्वर्तिनी संवादक्रमे एतस्मिन् अस्माभिः सह संवादार्थम् उपस्थितः अस्ति पद्मश्रिया सभाजितः कश्चन अतिथिविशेषः। तेलुगु संस्कृत भाषयोः प्रसिद्धः कविः, अवधान सरस्वती पीठस्य पीठाधिपतिः, भारतस्य च एकमात्रं बृहद्विसहस्रावधानी च असौ अस्ति ब्रह्मर्षिः डॉक्टर माडुगुल नागफणी शर्मवर्यः। महोदय, सर्वप्रथमम् एतस्मिन् संवादक्रमे हार्द्यं स्वागतं करोमि। नमो नमः। आशीः। ज्ञातुकामाः वयं यत् वस्तुतः अवधानं किं भवति, अथ भारतीयज्ञानपरम्परायाम् एतस्य किं माहात्म्यं भवति। श्रीमहागणाधिपतये नमः। ऐं महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। प्रप्रथमतया आशुश्लोकेन सरस्वतीं सम्प्रार्थ्य समाधानं ददामि। श्रीमन्मङ्गलधारणं श्रितजगद्वाञ्छावलेः पूरणं कल्याणाभरणं कलावितरणप्राणं कुसुम्भारुणं मञ्जीरावरणं महाकविमनःपङ्केरुहप्रेरणं अम्बायाः चरणं व्रजामि शरणं वाग्वैदुषीकारणम्। एवं अवधानं नाम काचन यौगिकविद्या योगविद्या इयम्। अष्टाङ्गयोगविषये अवधानविद्या अन्तर्भूता भवति। प्रायशः इयमेव विद्या साहित्ये अष्टावधानं, शतावधानं, सहस्रावधानम् एवं रीत्या श्रूयते। 200 विद्वद्वरेण्याः पृच्छकत्वेन ते वर्तन्ते। 200 तत् बृहत् इत्यस्य 200 संख्यायाः अपि अधिकाः 100 विद्वांसः यत्र प्रवर्तन्ते तद् बृहद्200 एतत् बृहद्200 संस्कृत आंध्र भाषयोः न्यूनाधिकतया 50 दिनेषु मया कृतं। ज्ञातम् अस्माभिः यत् भवान् यदा 14 वर्षदेशीयः आसीत् तदा प्रथमवारं भवता अवधानं कृतमासीत्। ततः प्रभृति एतावत्पर्यन्तं प्रायः 200 अवधानसत्राणि भवता कृतानि। वस्तुतः कीदृशः अस्ति भवदीयः अनुभवः? उदाहरणतया वच्मि। अहम् एकस्मिन् सदसि एकः विद्वान् एवं पृष्टवान्, एवम् अपृच्छत्, किमिति? तत्र रूप तेरा मस्ताना, प्यार मेरा दीवाना एवं दत्तपद अंशः वर्तते। 4 पदानि दत्वा अभीष्टं कमपि अंशं दत्वा अस्मिन् अंशे प्रयोक्तुं शक्याः एतानि पदानि प्रयोज्यानि इति उच्यते केनापि विदुषा। एवं कोऽपि पृष्टवान्। तत्सन्दर्भे रामस्य चरितम् अधिकृत्य, रामं श्रीरामम् अधिकृत्य श्लोकः वक्तव्यः अस्ति। नीलाभ्ररूपते राम, रूपतेरा, नीलाभ्ररूपते राम, समस्तानां शुभङ्कर। मस्ताना इति पदं वर्तते तत्र। नीलाभ्ररूपते राम समस्तानां शुभङ्कर, तत्तथा प्यार मे रामे दीवाना। चतुर्थं पदं नदीवानन्दवर्धन, नदी इव आनन्दवर्धन हे श्रीरामचन्द्र इति सद्यः पूरितः श्लोकः। एवं तत्र किं भवति? तत् दत्तपदांशे दत्तपदांशानि चित्रविचित्राणि भवितुमर्हन्ति। श्लोकः अपि तथा चित्रं रम्यं यथा सर्वैरपि अवगन्तुं शक्यते तथा एव भाव्यः अयं श्लोकः। एवं अतीव रम्यत्वं तत्र अनुभवे भवति सदा। एवं शब्द संरचना क्रमे ज्ञातुकामः नाम भारतीय भाषाः याः सन्ति तत्रापि विशेषरूपेण संस्कृतम् अत्यन्तं समृद्धा इयं भाषा अस्ति।
वस्तुतः संस्कृत तेलुगु भाषयोः अथ अन्यासामपि भारतीयभाषाणां कथं स्थितिं भवान् अद्यत्वे अवलोकयति? अद्य कः विशेषः इति चेत् अस्माकं प्रभुत्वाधिनेतारः ये वर्तन्ते ते महान्तः भारतीयविद्यापरम्परायाम् एताद् अवधानादिकादीनि यानि वर्तन्ते, अवधानादिकाः याः कलाः विद्याः वर्तन्ते तासां विषये ते अतीव बद्धश्रद्धाः वर्तन्ते। सर्वभारतीयभाषासु संस्कृतमेव प्राधान्यम् उपभजते। संस्कृतप्राणिन्यः सर्वा अपि भारतीयभाषाः, संस्कृतप्राणवत्यः सर्वा भाषाः अपि, एवं संस्कृतमूलकाः सर्वाः अपि भारतीयभाषाः अद्य उद्ध्रियन्ते, अद्य समाद्रियन्ते। सत्यं, तस्मात् एव वस्तुतः राष्ट्रियशिक्षानीतौ भारतीयभाषासु प्रारम्भिकम् अध्ययनं स्यात् इति तथा प्रशासनेन विचारितमस्ति। एवं नूतनविद्याविधानमपि अत्रैव स्वीक्रियते। सत्यम्। एवम् एतस्मिन्नेव क्रमे भवान् प्रसिद्धः कविः अस्ति, विविधानि महाकाव्यानि भवान् रचितवान्। वस्तुतः कानि तानि महाकाव्यानि अथवा काः रचनाः तादृशाः, किं च तासां माहात्म्यं? मया संस्कृतान्ध्रभाषयोः न्यूनाधिकतया 40 अधिकरचनाः कृताः द्वयोः भाषयोः। रैते राजु इति आन्ध्रे महाकाव्यमस्ति, मम पद्यकाव्यम्। एवं संस्कृते विश्वभारतम् इति 370 आर्टिकल् एतत् अधिकरणस्य निष्कासन अनन्तरं सद्यः तत्र सरस्वती पीठाधिस्वरूपिणी माता एषा आगता मम पुरतः। किं करोषि भवान्? अत्र शारदा काश्मीरेषु सरस्वती इति खलु वाक्यम्। एवं काश्मीरस्थिता या सरस्वती सा समागता मम सविधौ आगत्य किं कुर्वन् भवान् अत्र आस्ते? एवं एतदधिकृत्य सरस्वत्याः शारदायाः कृपा भवितुं शारदा समर्चनं कर्तुम् एषा मुखद्वारः भवति। एवं एतदर्थं काव्यं करोतु इति तदा विश्वभारतं मया रचितं। 700 श्लोकाः अत्र विद्यन्ते अस्मिन् महाकाव्ये। महोदय, अस्माकम् एषः वार्तावली इति कार्यक्रमः अनतिचिरमेव 10 वर्षयात्रां प्रपूरितवान्। अथ अस्माकं 500 अपि अनतिचिरमेव पूर्णतां गताः। एतस्मिन् अवसरे प्रधानमन्त्रीवर्यस्य शुभकामनापत्रमपि अस्माभिः प्राप्तम्। एतत् सर्वमपि संयोज्य किमपि आशुकाव्यं करोतु। भवतु अतीव समीचीनम्। अत्र अस्माकं भारतीयानां भाग्यवशात् प्रभुत्वस्य अधिनेतारः मोदी महाभागाः वर्तन्ते। अस्माकं भाग्यवशात् किमर्थमिति चेत् अस्माकं भाषाणां समुद्धर्ता संस्कृतेः समुद्धर्ता एवमेव मया उच्यते। रामो धर्मधनुर्धारी कृष्णो व्यूहधुरन्धरः। एवं रामकृष्णौ रामो धर्मधनुर्धारी कृष्णो व्यूहधुरन्धरः। धर्मं व्यूहं समं धृत्वा धर्मं व्यूहं समं धृत्वा मोदी संसेवते प्रजाः। वार्तावली च सा दिव्या 10 वर्षा शुभात्मिका। वार्तावली च सा दिव्या 10 वर्षा शुभात्मिका। 50 गुणैर्गण्या। एवं 50 गुणैर्गण्या सर्वेषां नतिसन्नुता।
వార్తావళీ చిరం జీయాత్ యథా దీపావళీ తథా వార్తావళీ చిరం జీయాత్ యథా దీపావళీ తథా భారతీయ మహాభాషా సంస్కృతేశ్చ వివర్ధనీ ఏవం భవతు. మోదీ మహాభాగస్యాపి తత్ర అభినందనం అధిగతవతి ఏషా చిరం జీయాత్ వార్తావళి. अस्तु महोदय, शोभनं, बहु शोभनम्. अत्यन्तं हर्षान्विताः वयम्, अथ अस्माकं समग्रः अपि गणः एतस्मै ज्ञानप्रदाय संवादाय, विशेषरूपेण अवधानसम्बद्धाय संवादाय भवान् समयं कल्पितवान्. तदर्थं वार्तावलीगणपक्षतः, दूरदर्शनसमाचारपक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि. नमो नमः. अवधानकलापरम्परायाः साक्षात् दिग्दर्शकः सिद्धः संवादः एषः. अधुना प्रस्तुतिक्रमे अग्रे संस्कृतसङ्गीतनिर्झर्यां किमस्ति विशिष्टम् इत्येतस्य ज्ञापनस्य अस्ति समयः. एवं वस्तुतः वन्दे मातरम् इत्येतस्य अस्मदीय राष्ट्रगीतस्य अनतिचिरमेव जाता सार्धैकशतवर्षपूर्तिः इति जानीमः एव वयम्. तर्हि एतत् प्रसङ्गे वन्दे मातरम् इत्येतस्य गीतस्य संस्करणं संस्कृतसङ्गीतनिर्झर्यां प्रस्तुमः अधुना.